नमस्सर्वेभ्यः। अद्य समासवर्गस्य नवमः पाठः। अद्य वयं तत्पुरुषसमासस्य प्रभेदाः पञ्चसमासाः ये सन्ति, नै समासः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः, एतेषां पञ्चानां स्थूलपरिचयम् उदाहरणानि च पश्यामः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे, न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। समासप्रकरणे कर्मधारय समासस्य प्रभेदाः गतवर्गे दृष्टाः। तत्र समासः प्राधान्येन चतुर्विधः: तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः, अव्ययीभावः इति। तत्पुरुषसमासे पुनः सामान्यतत्पुरुषः, कर्मधारयः, द्विगुः, नैप्रभृतयः इति चत्वारः भेदाः सन्ति। सामान्यतत्पुरुषे प्रथमा, द्वितीया, तृतीया इत्यादि समासाः ज्ञाताः। कर्मधारयसमासे नवप्रभेदाः भवन्ति। विशेषण पूर्वपदकर्मधारयः प्रधानः कर्मधारयः अयमेव, यत्र पूर्वपदं विशेषणं भवति, उत्तरपदं विशेष्यं भवति। नीलः, मेघः, नीलमेघः इति उदाहरणम्। विशेषण उत्तरपदकर्मधारयः केषुचित् विशिष्टप्रयोगेषु विशेषणम् उत्तरपदं भवति। तत्र सामान्यतः तद्विशेषणं निन्दावाचकं वा स्तुतिवाचकं वा भवति. It is a rare samasa compared to the Visheshana Purvapada. So Visheshana Purvapada is the normal case. Kadachid apavatatvena Visheshanam Uttarapadam bhavati. Visheshana Ubhayapada Karmadharayah Padadvayamapi Visheshanam bhavati. Ekasyaiva Visheshanam Kritam cha tadakritam cha kritakritam. Asya aparamapi udaharanam Raghuvamsha वर्गे अस्माभिः दृष्टं पीतप्रतिबद्धवत्सः। पीतश्च पूर्वं पीतः पश्चात् प्रतिबद्धः इति। एतादृशाः समासाः विशेषण उभयपदकर्मधारय समासाः इति कथ्यन्ते। उपमानपूर्वपदकर्मधारये पूर्वपदम् उपमानवाचकं भवति, उत्तरपदं साधारणधर्मवाचकं भवति। कुसुमम् इव कोमलं कुसुमकोमलं, तत्र कुसुमम् उपमानं, कोमलत्वं साधारणधर्मः। उपमान उत्तरपदकर्मधारये तु उत्तरपदम् उपमानं भवति, पूर्वपदम् उपमेयवाचकं भवति। नरः व्याघ्रः इव नरव्याघ्रः इत्यादि। तत्र सामान्यतः उत्तरपदं श्रेष्ठत्वबोधकं भवति। बहुषु अन्यदपि अस्ति, किन्तु सामान्यतः तथा भवति। संभावना पूर्वपदकर्मधारये पूर्वपदं संज्ञावाचकं नामधेयं भवति. So the first purvapada is the name of the uttarapada. Okay, it's a specific case, it's a proper noun, whereas the uttarapada is a common noun. Ganga iti nadi, Ganga nadi. Avadharana पूर्वपदकर्मधारये avadharana bhavati. Purvapadam avadharana vachakam. So it represents a type of uttarapada. Say dhanam vidya eva dhanam, vidya rupam dhanam vidya dhanam ityuchyate. Madhyamapadalopah iti kaschit samasah yatra पूर्वपदं समस्तपदं भवति, तत्र कस्यचित् भागस्य लोपः भवति अर्थम् आश्रित्य। शाकप्रियः पार्थिवः, शाकप्रियः इति विशेषणं, पार्थिवः इति विशेष्यम्, अतः वस्तुतः विशेषणपूर्वपदकर्मधारयः। तत्र पूर्वपदे कस्यचित् भागस्य लोपः क्रियते, शाकपार्थिवः इति प्रयोगः। अयं समासः प्रयोगम् आश्रित्य एव ज्ञातव्यः। सर्वत्र एतादृशेषु लोपः भवति इति नास्ति। यत्र तादृशाः प्रयोगाः सन्ति तत्र अर्थबोधार्थं, actually it is the reverse, समस्तपदं भवति, तस्य अर्थबोधार्थं अस्माभिः किञ्चित् पदं योज्यते विग्रहवाक्ये।
मयूरव्यंसकादिः इति अपरः समासः अस्ति. So it is a miscellaneous class of words. So tatpurusha samasas which do not belong to any other category are collected in that class. Okay. So atra कोविदस्तरे परीक्षार्थं षड् विधानां कर्मधारय समासानां अध्ययनं करणीयम् अस्ति. Okay. अत्र किमर्थं कंसेषु एतानि पदानि इति चेत् they are not actually part of the samasa. This iva, iti, eva इत्यादि वस्तुतः समासः कुसुमं कोमलम् इत्येतयोरेव. तत्र उपमानत्वम् अस्ति इति बोधयितुम् इव इत्यस्य प्रयोगः. एवमेव गंगा नदी यथा नीलः मेघः एवं गंगा नदी इत्येव विग्रहः. तत्र गंगा इत्येषः संभावनावाचकः इति बोधयितुम् इति शब्दस्य प्रयोगः. एवम् अवधारणार्थं बोधयितुम् अत्र एव. So these words are not part of the samasa, they are just there to bring out the meaning of the samasa. अग्रिमः समास प्रभेदः नै प्रभृतयः इति तत्पुरुषसमासः एव. So अयमपि एते अपि समासाः तत्पुरुषसमासे एव अन्तर्भवन्ति. तत्र पञ्च समासाः सन्ति. Unlike कर्मधारय, there is no common factor in these. कर्मधारयः तत्र सर्वत्रापि अस्ति. पूर्वतन प्रभेदेषु सर्वेपि कर्मधारय समासाः एव. किन्तु अत्र नै प्रभृतिषु परस्परं सम्बन्धः इति कोऽपि नास्ति. So it is just 5 samasas which are clubbed together as one. तत्र नै तत्पुरुषः न धर्मः अधर्मः इति उदाहरणं. कु समासः कुत्सितः पुरुषः कुपुरुषः. प्रादिसमासः शोभनं भाषितं सुभाषितम्. अत्र एकैकम् उदाहरणम् अस्ति. सर्वेषामपि विवरणम् इदानीमेव पश्यामः. गति समासः अशुक्लं शुक्लं कृत्वा शुक्लीकृत्य. उपपद समासः कुम्भं करोति इति कुम्भकारः. अत्र परिवृत्तमस्ति. कुम्भं करोति इति विग्रहवाक्यं, कुम्भकारः इति समस्तपदम्. एतान् समासान् इदानीं पश्यामः. कः नियमः, कथं समासः भवति इति. प्रायेण सरलाः एव एते समासाः. नै तत्पुरुषः प्रथमः. तत्र नञ् इति न इति यदव्ययम् अस्ति तस्य व्याकरणपरिभाषायां नै इति कथ्यते. व्याकरणरीत्या यत्र पश्यामः तत्र नै इति एकमस्ति, न इति अन्यदस्ति. कश्चित् लघु भेदः अस्ति. न इति स्वीकुर्मः. इदानीं न इति पूर्वपदं भवति. उत्तरपदं यत्किमपि सुबन्तं भवितुम् अर्हति. नै इत्येतत् अव्ययं यत्र पूर्वपदं भवति तदेव नै समासः अथवा नै तत्पुरुषसमासः इति उच्यते. बहु प्रसिद्धः समासः. बहूनि उदाहरणानि दृश्यन्ते. न धर्मः अधर्मः, न सत्यम् असत्यं, न आचारः अनाचारः, न अपेक्षितम् अनपेक्षितम् इति उदाहरणानि भवन्ति. नै तत्पुरुषे ज्ञातव्यः एकः एव अंशः. कुत्र अ भवति, कुत्र अन् भवति. अत्र पश्यन्ति चेत् अधर्मः असत्यम् इत्यस्ति. अत्र तु अन् आचारः अन् अपेक्षितम् इत्यस्ति. अत्यन्तं सरलः नियमः. यदि हलादिः शब्दः भवति तत्र अ इति योजयामः पूर्वं. यदि अजादिः भवति तत्र अन्. अच् हल् इति सर्वे जानीयुः. अच् इत्युक्ते स्वराः, vowels. So if the word begins with a swara, we add an before it. If the word begins with the hal, that is a consonant, we add a before it. स एव नियमः. यथा धर्मः इत्यस्ति चेत् अधर्मः, कार्यम् अकार्यम्, ज्ञानम् अज्ञानम्, विद्या अविद्या,
भेदः अभेदः इति। तदेव यत्र स्वरात् एवमेव हिंसा अहिंसा इति। यत्र आदौ स्वरः भवति यथा अर्थः अनर्थः अनर्थः, आदिः अन आदिः अनादिः, इच्छा अनिच्छा, ईप्सितम् अनीप्सितम्, एकम् अनेकम्, न एकम् अनेकम्. So anekam is not one. We say it is many, किन्तु अर्थः तु न एकम् अनेकम्, न औषधम् अनौषधम्. एवं यत्र उत्तरपदम् अजादि भवति तत्र अन् इति भवति, नै एव. So it is actually na itself, but it takes two forms. Okay, so हलादि पदं भवति चेत् अ इति भवति, अजादि भवति चेत् अन् इति भवति. Is it similar to the concept of a and an used in English? Something similar, even though a or an do not have the negative meaning. Atra ubhayamapi negation nayaha arthaha asti. Kintu, yeah, I mean, we use an when the following thing begins with a vowel. Ataha tat samyam tu asti. Idanim kaschid abhyasah अत्र न इत्यनेन सह समासः करणीयः. ये इच्छन्ति कृपया हस्तम् उन्नयन्तु. श्रीमती. अकर्म अकर्म अकर्म, न कर्म अकर्म. सम्यक्. आश्रितः अनाश्रितः अनाश्रितः. तत्र आ इति स्वरः अस्ति, अतः अनाश्रितः. न आश्रितः अनाश्रितः. मोहनन् महोदय. अज्ञः अज्ञः, न ज्ञः अज्ञः. ज्ञः इत्युक्ते यः ज्ञानी, यः जानाति सः ज्ञः. न ज्ञः अज्ञः, मूर्खः इत्यर्थः. उद्वेगः अनुद्वेगः अनुद्वेगः, न उद्वेगः अनुद्वेगः. सम्यक्. फलाकांक्षी न फलाकांक्षी फलाकांक्षी अफलाकांक्षी. न सत् असत् असत्, न सत् असत्. सम्यक्. अभिसन्धाय अनभिसन्धाय अनभिसन्धाय. सम्यक्. इच्छन् इच्छन् अनिच्छन् अनिच्छन्. अनिच्छन्. सम्यक्. अनिच्छन्. एते सर्वेपि शब्दाः भगवद्गीतायाम् उपयुक्ताः. If you recognize this one, so अनिच्छन्नपि वार्ष्णेय इति तदित्यनभिसन्धाय. नासतो विद्यते भावः, अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते एट्सेट्रा. सो तावदेव नै समासे यदि हलादिः अस्ति तर्हि अ, यदि अजादिः अस्ति अन् इति स्मर्तव्यम्. अत्र एकः प्रश्नः अस्ति, तस्य उत्तरम् अन्ते ददामि बहुव्रीहि समासस्य विषये. अनन्तरं पश्यामः. तत्र निस् निर् इति अत्रैव भवति वा इति. न, निस् निर् इति अग्रे प्रादिसमासः इति पश्यामः, तत्र भवति. अत्र नास्ति, अत्र न इत्येव. अभिसन्धाय इति तद्विषये आलोचनं कृत्वा, तद्विषये तस्य अपेक्षां कृत्वा इत्यर्थः. अनपेक्ष्य अनभिसन्धाय इति. अग्रे कु समासः द्वितीयः नै प्रभृतिषु. अयमपि सरलः. कु इति अव्ययं पूर्वपदं भवति, सुबन्तेन सह समासः भवति. कु इति अव्ययं कुत्सार्थे अस्ति.
So ku is an avyaya which indicates contempt. Just like na indicates negation, ku ityasya nindarthakatvam asti. अतः निंदा बोध्यते कु इत्यनेन. कुत्सितः पुरुषः कुपुरुषः, an evil man. कुत्सिता बुद्धिः कुबुद्धिः. कुत्सितं कर्म कुकर्म. तत्र उत्तर पदस्य लिंगम् आश्रित्य विग्रहवाक्ये लिंगं भिद्यते. कुत्सितः कुत्सिता कुत्सितम् इति. किन्तु समासे तु सर्वत्र कु इत्येव. यतोहि अव्ययमस्ति, तत्र भेदः नास्ति. सो कु इत्येव उपयुज्यते. कुत्सितं कर्म कुकर्म इति. समस्त पदस्य लिंगं तु उत्तरपदस्य लिंगं. कुपुरुषः इति पुल्लिंगे, कुबुद्धिः इति स्त्रीलिंगे, कुकर्म इति नपुंसकलिंगे. कर्म कर्मणि कर्माणि, कुकर्म कुकर्मणि कुकर्माणि इत्येव भवति. अत्रापि कश्चित् विशेषः अस्ति. यथा नै समासे अ अन् इति भवति, एवं कुसमासे कु कत् इति भवति. यदि हलादि पदमस्ति तदा कु इति भवति. यदि अजादि पदमस्ति तदा कत् इति भवति. तस्य कु इत्येव अर्थः. अतः कार्यं कु कार्यं, राष्ट्रं कु राष्ट्रं, भोजनं कु भोजनं, वृक्षः कु वृक्षः. यत्र आदौ हल् अस्ति तत्र कु इत्येव भवति. यत्र तु आदौ स्वरः अस्ति, कुत्सितम् अन्नं कदन्नं, कु अन्नम् इति स्थिते कु इत्यस्य स्थाने कत् इति भवति. तत्र जष्ट्वसन्धिः कदन्नं. कुत्सितः अश्वः कदश्वः. कुत्सितः उपदेशः कदुपदेशः. कुत्सितः ऋषभः कदर्षभः. स्वरादि पदं भवति चेत् कत् इति भवति. हलादि पदं भवति चेत् कु इति भवति इति विशेषः. कु इत्युक्ते कवर्गः वा इति तत्तु व्याकरणे. व्याकरणशास्त्रे अकुह विसर्जनीयानां कण्ठः इत्यत्र कु इत्युक्ते कवर्गः इत्यस्ति. किन्तु एतादृश समासे कु इत्यस्य निन्दावाचकत्वमेव. अत्र कु इत्यस्य निन्दितं निन्दार्हम् इत्यर्थः. कदन्नम् इत्युक्ते यदन्नं नष्टं, सो यदा ह्यः रात्रौ कृतम् अद्य प्रातः सम्यक् नास्ति इत्यादि. सो तादृशं कदन्नम् इत्युच्यते. तत्र कु समासे केचन विशेषशब्दाः सन्ति. विशेषरूपाणि कुत्रचित् दृश्यन्ते. यथा कुपुरुषः कापुरुषः इत्यपि प्रयोगः अस्ति. कुत्सितः पुरुषः कुपुरुषः इत्यपि अस्ति. कु इत्यस्य स्थाने कापुरुषः इत्यपि प्रयोगः क्रियते. एवं कवोष्णम्, उष्णं कवोष्णम्. अधिकम् उष्णं नास्ति, बहु न्यूनम् उष्णम् अस्ति इत्यर्थे कवोष्णम् इति प्रयोगः. कतृणं, कुत्सितं तृणं. तत्र तृणम् इति वस्तुतः हलादि, अतः कुतृणम् इति भवेत्. किन्तु विशिष्य कतृणं, कद्रथः इति प्रयोगाः सन्ति तावदेव. कुत्सितः रथः कद्रथः. तृणं रथः इत्यत्र हलादित्वे अपि कत् इति श्रूयते. एवमेव कापथं, कुत्सितः पन्थाः, कुत्सितः मार्गः इत्यर्थे कापथम् इति भवति. यदि मार्गः एव अस्ति कुमार्गः, कुत्सितः मार्गः कुमार्गः, तस्मिन् अर्थे यत्र पथिन् शब्दः अस्ति तत्र कापथम् इति. विशेषरूपाणि ज्ञातव्यानि. सामान्यनियमः तु हलादि चेत् कु, अजादि चेत् कत् इति भवति. अन्यः कश्चित् प्रश्नः, कुजलं वा कज्जलं वा इति. तत्र कज्जलम् इति शब्दः अस्ति, किन्तु तत्र जलस्य सम्बन्धः नास्ति. कज्जलम् इस्
it is what the anjanam netrasya yat krishnavarnasya etad bhavati tasya kajjalam iti nama asti. Or even the coke, when it is coal, when it is burnt, it is called kajjala. Okay, so kutsitam jalam kajjalam na. Kajjalam iti padam asti, kintu kutsitam jalam na. Kutsitam jalam tu kujalam eva. अयं कुसमासः यत्र पूर्वपदं कु इति भवति अथवा कदाचित् तु कत् इति भवति. तृतीयः प्रभेदः अस्ति एतेषु प्रादिसमासः इत्युच्यते. कः अर्थः? प्रादयः पूर्वपदं भवन्ति, सुबन्तः उत्तरपदं भवति. प्रादयः नाम के इति प्रश्नः. प्रादयः इति 22 santi. So they are more commonly known as upasargas. Okay, so pra, para, apa, sam, anu, ava, nis, nir, dus, dur, vi, ang, ni, adhi, api, ati, su, ut, abhi, prati, pari, upa, ete pradayah. So there are 22 words. They are actually avyayas. More commonly they are used as prefix to a dhatu. Dhatunam upasargatvena prasiddhaha te eva pradayah yatra samase purvapadam eteshu anyatamam bhavati saha pradisamasah iti uchyate. Udaharanani pashyamah. Pragatah acharyah pracharyah. Tatra pra acharyah. प्र इति प्रादिः. शोभनं भाषितं सुभाषितं. तत्र समासे पूर्वपदं प्रादिषु अन्यतमं भवति. सु इत्यस्य अर्थः शोभनम् उत्तमम् इत्यर्थः. सुभाषितम्. अतिदेवः देवम् अतिक्रान्तः. He who has excelled even a god. सः अतिदेवः इति कथ्यते. Vigatah arthat vyarthah, that which deviates from any purpose. So that which has no purpose is vyartha. Vi arthah vyarthah. Abhigatah mukham abhimukha. So facing towards ityarthe abhimukha iti bhavati. Ete samasaha pradi samasaha. Okay, so प्रगतः इत्यत्र वस्तुतः प्र इत्यस्य गतः आचार्यः प्राचार्यः. आचार्यः पूर्वम् आचार्यः आसीत्, इदानीं ततः अग्रे गतः इत्यर्थः प्राचार्यः. सो ही इज सामान्यतः प्राचार्य शब्दः प्रिन्सिपल अथवा मुख्यः यः भवति संस्थायाः सः प्राचार्यः. पूर्वम् आचार्यः आसीत्, इदानीं ततः अग्रे गतः इत्यर्थः. यथा प्रपितामहः, पूर्वं सः पितामहः आसीत्, यदा पौत्रस्य कश्चित् पुत्रः जातः तदा एषः अग्रे गतवान्. So he was a grandfather, he got a promotion इत्यर्थे प्र इति गतः इति प्रगतः इति विग्रहवाक्ये उच्यते. एकः प्रश्नः बहुभिः पृच्छ्यते, एतत् सर्वमपि मध्यमपदलोपः वा इति. मध्यमपदलोपः इति न. अस्य विषये इतोपि अग्रे पश्यामः. नित्यसमासाः इति भवन्ति. वस्तुतः अत्र प्र आचार्यः इत्यनयोरेव समासः. एवं सुभाषितं, तत्र सु इत्यस्य अर्थं बोधयितुं शोभनम् इति अस्माभिः उच्यते. एवमेव अति इत्यस्य अर्थं बोधयितुम् अतिक्रान्तः इति. तत्तु पृथगेव पदम् इत्युच्यते. अतिक्रान्तः इत्यत्र लोपात् न भवति is one thing. The other thing is there is no visheshana visheshya bhava in many cases. कदाचित्तु भवति, किन्तु देवम् अतिक्रान्तः मध्यमपदलोपी कर्मधारये तत्र विशेषण विशेष्य भावः भवति. पूर्वपदं सर्वदा विशेषणं भवति, उत्तरपदं विशेष्यं भवति. अत्र तु एवं न. अतिक्रान्तः देवम्, अतिक्रान्तः देवः न. शाकप्रियः पार्थिवः, घृतपूर्णः घटः, तत्र सर्वत्रापि समानाधिकरण्यम् अस्ति कर्मधारय समासे. अत्र समानाधिकरणं करण्यं नास्ति.
तत्र पूर्वपदम् अर्थबोधकमेव. These प्रादिसमास is a नित्यसमास. नित्यसमासस्य विषये अहम् अग्रे वक्ष्यामि. तत्र पूर्वपदस्य अर्थं बोधयितुं किञ्चित् पदम् उपयुज्यते तावदेव. अत एव अत्र अन्यदपि वक्तुं शक्यते. Okay, so शोभनं भाषितम् इत्यस्य स्थाने सुष्ठु भाषितम् इत्यपि वक्तुं शक्यते. उत्तमं भाषितम् इत्यपि वक्तुं शक्यते. तत्र विग्रहवाक्यं केवलम् अर्थं बोधयति. तत्र अन्यदपि उपयोक्तुं शक्यते इति एकः अंशः. सम्यक् कृतं संस्कृतम् अत्र प्रादिः वा इति न, तत्र तु उपसर्गत्वम् अस्ति. यत्र एतत् संकृतं, तत्र सम् इत्यस्य कृत इत्यनेन वक्तुं शक्यते, प्रादिसमासः एव संस्कृतम् इत्यत्र. अत्र अपरः अंशः अस्ति. This is an exception to the uttara padartha pradhanya. So this is not uttara padartha pradhana. Uttara padasya lingam bhaved iti nasti. Vastutah atra purva padasya lingam bhavati. Yatha atikrantah devam atidevah ityasti. अथवा प्रगतः आचार्यः प्राचार्यः. प्रगता इत्यस्ति चेत् तत्र प्राचार्या इति भवति. देवम् अतिक्रान्तः, देवम् अतिक्रान्ता इति स्त्रीलिङ्गम् अस्ति चेत् अतिदेवा इति भवति. देवम् अतिक्रान्तम् अतिदेवम् लिङ्गत्रये अपि सामान्यतः भवति. व्यर्थः व्यर्था व्यर्थम्, अर्थात् विगतः व्यर्थः, अर्थात् विगता व्यर्था, अर्थात् विगतं व्यर्थम्. एवं पूर्वपदस्य लिङ्गम् आश्रित्य समस्तपदस्य लिङ्गं भवति सामान्यतः. Okay, so there are two kinds of प्रादिसमास. वस्तुतः प्रादिसमासे इतोपि अग्रे ज्ञातव्यं बहु अस्ति. प्रादिसमासस्य नियमाः बहुधा भवन्ति. कदाचित् अत्र उभयं समानविभक्तौ भवति, कदाचित् भिन्न भिन्न विभक्तौ भवति. अस्मिन् स्तरे just make an attempt to know the common examples. So agre tasya savivaranam pathitum shakyate. Okay, it is a special samasa. tat purushe api samanyatah yatha bhavati tatha na. पूर्वपदस्य लिङ्गं वचनम् इत्यादिकम् अनुसरति. तत्र अर्थः अपि विशिष्टाः अर्थाः भवन्ति. इदानीं तु एतानि उदाहरणानि जानन्तु. प्रादिसमासः इत्युक्ते यत्र पूर्वपदं प्रादिषु अन्यतमम् अस्ति. So you see a samasa where you have it as a pradi, then we have it as pradisamasa. Okay. चतुर्थः समासः गतिसमासः इति कथ्यते. गतिः, गतिसमासे गतिः पूर्वपदं भवति. Okay, so all these samasas are where the samasa is named after the purvapada. What is the purvapada? Yatra nai purvapadam bhavati saha nai samasah. Yatra pradihi purvapadam bhavati saha pradi samasah. Evam yatra gatihi purvapadam bhavati saha gati samasah iti kathyate. Gatihi ityapi vyakaranasya vishishta kachit samjna bhavati. गतिः इति बहूनां पदानां संज्ञा अस्ति. अत्र बहु प्रसिद्धानि उदाहरणानि च्वि प्रत्ययान्तानि भवन्ति. च्वि इति कश्चित् प्रत्ययः अस्ति, तद्धित प्रत्ययः. अभूत तद्भावे च्विः इति उच्यते. उदाहरणं पश्यामः चेत् ज्ञायते. अशुक्लं शुक्लं कृत्वा. So that which was ashukla, not white, so it is made white. So to whiten ityarthah yah asti. Shukli kritya. Tatra shukli iti chvi pratyayantah. Tasya kritya ityanena
समासः भवति। वस्तुतः कृत्वा इत्यनेन समासः भवति, तत्र क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। अतः शुक्लीकृत्य, to whiten something which was not white. Asvacham swacham kritva swachhikritya. So that which was not clean is made clean. So abhuta tadbhava, yaha tadrishaha nasit saha tadrishaha kritaha ityarthe chvi pratyayah upayujyate. So swachhikritya, abhasma bhasma kritva, भस्मीकृत्य इत्येतादृशानि उदाहरणानि गति समासे अंतर्भवन्ति. Again, this is only one part of गति समास. बहुत्र गति समासः भवति. प्रमुखम् उदाहरणम् एतदस्ति. इदानीम् अत्र अभ्यासः. विग्रहवाक्यं वक्तव्यं. कानिचन समस्तपदानि सन्ति, तेषां विग्रहवाक्यं वक्तव्यम्. लता भगिनी. नमस्ते भगिनी. असरलं सरलं कृत्वा, असरलं सरलं कृत्वा सरलीकृत्य, to simplify. So that which was not simple is made simple. सरलीकृत्य. सम्यक्. स्पष्टीकृत्य. I cannot see the board now. It doesn't come. You cannot see. The last one. Now okay. Sarali. Spashtikrita. Spashtikritya. Kritya. विग्रहवाक्यं. अस्पष्टं स्पष्टीकृत्य. स्पष्टं स्पष्टं कृत्वा. स्पष्टं कृत्वा. Okay. अस्पष्टं स्पष्टं कृत्वा स्पष्टीकृत्य. स्पष्टीकृत्य means to clarify. So that which was not clear is made clear. अस्पष्टं स्पष्टं कृत्वा स्पष्टीकृत्य. उष्णीकृत्य. महादेवन महोदय. अनुष्णम् उष्णं कृत्वा उष्णीकृत्य. अनुष्णम् उष्णं कृत्वा उष्णीकृत्य. सो अत्र अनुष्णं न उष्णम् अनुष्णं नै समासः. अनुष्णम् उष्णं कृत्वा उष्णीकृत्य. रमा. अश्रेष्ठं श्रेष्ठं श्रेणी श्रेष्ठा श्रेष्ठा कृत्वा. This is not from Shrestha. This is from Shreni. Shreni. Oh, I don't know that. Ashre. You can just say it. Shrenihi iti padam. So na Shrenihi. Ashreni. Ashreni. Ashrena. Shrena kritva. Ikaranta. So kavim or harim. So ashrenim. Shrenim kritva. Ashrenim, shrenim kritva, shreni kritya. Shreni is order. So shreni kritya means you put something which was disordered, you put into order. Okay. So this is not always akaranta. Asmabhihi bahudha akarantanam kriyate kintu अन्येषाम् अपि भवति. अश्रेणीं श्रेणीं कृत्वा. श्रेणिः is order. So something which is ordered in a particular way. So अश्रेणीं श्रेणीं कृत्वा श्रेणीकृत्य. मृदूकृत्य. अमृदुं कृत्वा. अमृदुं मृदुं कृत्वा मृदूकृत्य. सामान्यतः अन्य अंतमस्ति चेत् you just elongate it. So shreni becomes shreni, mridu becomes mridu. Akarantanam tu ikarantah bhavati. So mridu kritya, softening. So yattu kathinamasi tat mridu kritya. Swadu kritya. स्वादुं कृत्वा अस्वादुं स्वादुं कृत्वा
Swadukritya. So adding taste, that which was tasteless is made tasty. Aswadum swadum kritva swadukritya. So eshaha gati samasaha. अत्र सर्वत्र कृत्य इत्यस्ति तदेव भवेदिति नास्ति. सरलीकृतम्, असरलं सरलं कृतं सरलीकृतम् इत्यपि प्रयोगः भवति. ओके, अत्र केचन प्रश्नाः सन्ति. तत्र विग्रहवाक्ये सर्वमपि द्वितीया विभक्तौ भवति वा इति. आम्, अत्र सर्वमपि द्वितीया विभक्तौ भवति. असरलं सरलं कृत्वा, अस्पष्टं स्पष्टं कृत्वा इत्यादि सर्वत्र द्वितीया विभक्तिः. What is the rule governing क्त्वा changing to ल्यप्? समासे अनैपूर्वे क्त्वोल्यप् इत्यस्ति. यत्र समासः भवति तत्र विशेष्य समासः इत्युक्ते गतिसमासः एव भवति. तत्र क्त्वा इत्यस्य स्थाने ल्यप् इति भवति. एवं एतदपि यत् वयम् उपसर्गः अस्ति चेत् किं क्त्वा इत्यस्य स्थाने ल्यप् इति वदामः. तत्रापि अयमेव, तत्र प्रादयः सन्ति, प्रादीनां गतिसंज्ञा अपि अस्ति. अतः गति समासः एव. Everywhere where we say that क्त्वा gets ल्यप् when preceded by an upasarga is because of the same rule. Wherever there is a samasa, the क्त्वा is replaced by ल्यप्. Can you please repeat once again gati samasa? So gati samasa is a samasa where gati is the purva pada and any subanta is the uttara pada. But gati is a specific term in Vyakarana which is given to many different particles. Okay, so one among them is the chvi. What we are seeing is only one type of gati samasa where the chvi pratyayanta is called gati. Okay, so chvi pratyayaha abhuta tadbhavarte bhavati. So chvi is used in the sense of making something which is not into of that type. Okay, so तादृशस्थले अत्र सर्वत्र गतिसमासः, गतिसमासस्य प्रसिद्धम् उदाहरणम् अत्र भवति. इतोपि बहुत्र गतिसमासः भवति. अनन्तरं can we use it in क्रियापदम्? आमां. सो अस्य वस्तुतः क्रिया तिङन्तयनापि प्रयोगः अस्ति. शुक्लीकरोति, सरलीकरोति, शुक्ली भवति, स्पष्टी भवति. च्वी प्रत्ययान्तस्य सर्वैः सह तिङन्तेन अपि प्रयोगः भवति. समासे तु क्त्वा ल्यप् इत्येतदेव. यतोहि तिङन्तेन सह समासः न भवति. So with tinganta you can use it with tinganta, but that will not be a samasa. Sarali will be a chvi pratyayanta and you will have the karoti or bhavati etc. Okay, so sarali karoti ityadi prayogah kartum shakyate, tatra samasah tu nasti. Samasah कृत्वा कृतः इत्यादि कृदन्तानामेव समासः भवति. अग्रे गच्छामः. The last kind of the nai prabhrati samasas is the upapada samasa. Upapada samasah बहु प्रसिद्धः. तत्र पुनः all these are technical terms of vyakarana. Pradi, gati, upapada etc. So atra upapadam purvapadam bhavati, कृदन्तेन सह समासः भवति इति व्याकरणरीतिः. सामान्यतः विग्रहवाक्ये तिङन्तम् अस्ति चेत् सः उपपदसमासः इति प्राथमिकस्तरे अवगमनम्. विग्रहवाक्ये एव तिङन्तं भवति, समासे तिङन्तं न. वस्तुतः तत्र समासः कृदन्तशब्देन भवति. उपपदम् इति किञ्चित् पदं भवति, कृदन्तपदं भवति, तयोः समासः. किन्तु सामान्यतः विग्रहवाक्ये यत्र तिङन्तम् उपयुज्यते. कुम्भं करोति इति कुम्भकारः, सूत्रं धरति सूत्रधारः, धनं ददाति धनदः, पंके जायते पंकजं, पंकजं कमलं, पंक is swamp. So पंके जायते इति पंकजं. सर्वं जानाति सर्वज्ञः. So यत्र
क्रियापदं विग्रहवाक्ये श्रूयते सः उपपदसमासः इति अस्मिन् स्तरे अवगच्छन्तु, because knowing upapada and understanding kridanta requires a bit of the sutra knowledge. Okay, sutradharena eva upapadasya kridantasya jnanam bhavati. So here actually kumbha is the upapada and kara is the kridanta. So dhana is the upapada and the is the kridanta. So ayamapi nitya samasah iti uchyate. इदानीं तु किं pattern यथा मया उक्तम् अस्मिन् स्तरे initially you should learn to recognize the patterns in samasas. So एतादृशाः समासाः उपपदसमासाः इति अधुना ज्ञायते चेत् सम्यक्. Okay. इदानीं शीघ्रम् अन्तिमः अभ्यासः. प्रसिद्धानि एव पदानि समस्तपदं वक्तव्यं. भयं करोति. भयं करोति भयंकर भयंकरः भयंकरः भयंकरी भयंकरम्. अयं विशेषः उपपदसमासः लिङ्गत्रये अपि भवति. सो भयंकरः भयंकरी भयंकरम्. सो भयंकरः राक्षसः, भयंकरी राक्षसी, भयंकरं किमपि कथनं, भयंकरं युद्धम् इत्यादि. So upapada can be in all three lingas, because karoti, kaha karoti, sahava sava tatva. Tatra karoti ityanena lingam na jnayate, kintu samastapade lingam bhavati. Jalam dadati. Jayashri Magini. जलद जलदा जलदम Jaladaha jalada jaladam. Trayamapi bhavati. Jalam dadati iti jaladaha jalada jaladam. Jaladaha ityasya tu meghaha ityarthaha asti visheshya, kintu jalada jaladam ityapi prayogaha kartum shakyate. Ambuni jayate. Ramakrishna Rao Mahoday. अंबुजः Ambujaha. अंबुजा अंबुजम Ambujaha ambuja ambujam. Ambujaha chandraha. Ambu ityukte jalam. So ambujaha chandraha. Ambuni jalat jale eva sahajataha. Ambuja lakshmihi. Ambujam kamalam. Evam lingatraye api bhavati. Bhashyam karoti. Mahadevan Mahodaya. भाष्यं करोति भाष्यकारः Bhashyakaraha. भाष्यकारी भाष्यकारः भाष्यकारी Bhashyakaram. Kimapi mitram. I mean, theoretically you can have it. Yadyapi etavata tu bhashyakaraha ityeva pullinge eva yatohi etavata ye bhashyakaraha te sarve pumamsah eva. Tathapi padam tu lingatraye api bhavati. Bhashyakrit ityapi asti. Sarvatra atrapi bhayakrit भयकृत भयनाशनः इत्युच्यते. अतः भयकृत भाष्यकृत सूत्रकृत भयकृत भयहृत इत्यपि अस्ति. यत्र यत्र करोति इत्यस्ति तत्र कारः इति एकं भवति, कृत् इत्यपि भवति. सो सर्वं जयति. सो कृत् इव सर्वं जयति इत्यस्य कोऽपि जानाति वा? प्रसिद्धं पदमस्ति. प्रयत्नं करोमि भगिनि. सर्वजयः सर्वजयः तदेव. यथा भाष्यकृत् तथा जयकृत् सर्वजयत्. सर्व धातुः कः जयति इत्यत्र? जि धातुः. जित् सर्वजित्. सर्वजित् सर्वजित् विश्वजित् इत्यादि शब्दाः सन्ति. तत्रापि उपपदसमासः. सर्वं जयति इति सर्वजित्.
सम्यक्। शास्त्रं जानाति महालक्ष्मी। शास्त्रज्ञः शास्त्रज्ञः शास्त्रं जानाति इति शास्त्रज्ञः शास्त्रज्ञा शास्त्रज्ञम्। तत्र सर्वजित् इत्यत्रापि लिङ्गत्रयम् अस्ति। लिङ्गत्रये अपि समानं रूपं सर्वजित् सर्वजितौ सर्वजितः लिङ्गभेदः नास्ति किन्तु लिङ्गत्रये अपि प्रयोगः भवति। शास्त्रज्ञः शास्त्रज्ञा शास्त्रज्ञम् इति एते सर्वेपि उपपदसमासाः। So I'll quickly sum up today's. अद्य वयं नै प्रभृति समासान् अधीतवन्तः। संक्षेपं वदामि अनन्तरं प्रश्नाः सन्ति चेत् उत्तरं ददामि। नै तत्पुरुषः यत्र न इति पूर्वपदं भवति। यदि शब्दः हलादिः अस्ति तदा अ इति श्रूयते अधर्मः। यदि तु शब्दः अजादिः तत्र अन् इति श्रूयते अनाचारः इत्यादि। कु समासे कु इति पूर्वपदं भवति। निन्दार्थे कु इति पदमस्ति। कुत्सितः पुरुषः कुपुरुषः। अत्रापि हलादि अस्ति चेत् कु भवति। अजादि पदं चेत् कत् इति भवति। कदन्नं कदश्वः इत्यादि। प्रादि समासे प्रादयः नाम उपसर्गाः सामान्यतः पूर्वपदं भवन्ति। सुभाषितं सु इत्यस्य शोभनम् उत्तमम् इत्यर्थः सुभाषितम्। गति समासे गतिसंज्ञकाः शब्दाः पूर्वपदं भवति। प्रसिद्धम् उदाहरणं च्वि प्रत्ययस्य भवति। अशुक्लं शुक्लं कृत्वा शुक्लीकृत्य इति। उपपदसमासः उपपदं पूर्वपदं भवति। तत् सामान्यतः विग्रहवाक्ये तिङन्त शब्दः श्रूयते। तादृशाः शब्दाः उपपदसमासाः भवन्ति। अभ्यासाः दीयन्ते अभ्यासं कुर्वन्तु तदा किञ्चित् स्पष्टता भवति। Okay, so all these is again it's not a complete or comprehensive dealing with these samasas. Especially these samasas are slightly special. Okay, one is in the linga, the other one being nitya samasas. Kinchit agre janimah, kinchit punah agrimastareshu api ज्ञास्यन्ति। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। Vinakrutya is categorized as upapada in Samskrita Bharati Samasa book. एवं वा? Vinakrutya iti upapada samasah va? Gati samasah eva bhavet. Vinakrutya is not an upapada samasa. कुत्र अस्ति? महाबलेश्वर भट्टानां पुस्तके अस्ति वा? पश्यामि अहं। किन्तु विनाकृत्य इति द्रष्टव्यं। कश्चित् विशिष्टं सूत्रम् अस्ति चेत् दृष्ट्वा वक्ष्यामि। सर्वज्ञः इति साधु वा? आम्, सर्वं जानाति इति सर्वज्ञः। इन्द्रजित्, आम्, इन्द्रं जितवान् इति इन्द्रजित्, तत्रापि उपपदसमासः एव। अरिन्दमः, सः अपि उपपदसमासः। अरीन् दमयति इति अरिन्दमः इति उपपदसमासः सत्यं। भाष्यकृत् इत्यस्य स्त्रीलिङ्गं रूपं किं? भाष्यकृत् इत्येव। तत्र तकारान्तः शब्दः, तत्र भेदः न दृश्यते। भाष्यकृत् इति लिङ्गत्रये अपि भाष्यकृत् इत्येव भवति। अहं शास्त्रपठने भाष्यद्वारा सरलीकृत्य पठामि। Is this correct usage? Shastram saralīkritya pathami iti shuddham. So simplifying the shastra. Kintu bhashyadvara shastram prayena na sarali bhavati. Itopi klishtameva bhavati because bhashya by default is actually much more complicated. Okay. Kintu vyakhyana saralīkritya pathami iti tu shuddham. भयकृत् इति कस्मिन् लिङ्गे? भयकृत् इति लिङ्गत्रये अपि भयकृत् इत्येव भवति। एतादृशाः कृत् इत्यन्ताः शब्दाः लिङ्गत्रये अपि रूपं समानं भवति।
कमलम् इत्यस्य सरोजा इति भवति वा सरोजम् इति भवति वा सरोजम् एव सरसि जायते इति विग्रहः तत्र कमल शब्दस्य अर्थे तु सरोजम् इत्येव काचित् श्री सरोजा इत्युक्ते लक्ष्मीः लक्ष्म्याः एव नाम अस्ति सरोजा इति सरसि जायते सापि समुद्रमथनकाले जाता इत्यतः सरोजा इति लक्ष्म्याः नामसु अन्तर्भवति Do all gati samasas end in lyap? No, not necessarily. As I said, sarali kritam ityapi bhavati. Sarali kritaha, sarali krita, sarali kritam ityadi. So, tatra samasah asti iti darshayitum samanyatah lyavantasya udaharanam diyate because the lyap clearly indicates the samasa. The lyap comes only because of the samasa. Ataha lyabantasya udaharanam diyate anyadapi bhavitum arhati. Saralam karoti ityapi shuddham va shuddham. Sarvatra sarali karoti ityeva prayoktavyam iti nasti. Saralam karoti ityapi upayoktum shakyate. Which is the subanta in gati samasa? The uttarapada is a subanta. Whenever you say whether it is a ktva pratyayanta or a krita, all those are subantas. Because all kridantas are subantas. Etattu smartavyam. Kridantanam swatantrena prayogaha na bhavati. Supratyayaha bhavanti. Ataha sarve kridantaha subantaha bhavantyeva. Okay. Why not bhayankaraha? Tatra tu vishishya sutram asti. Okay. So, divakaraha, nishakaraha ityadi vishishta shabdaha santi yatra karaha iti na bhavati karaha iti bhavati. Okay. Anubhavat jnayate athava sutreshu asti. Vishishta sutram asti. Any other questions? Bhringa ityasya tailam bhringaraja iti kimapi sasyam api syat. Okay, it didn't strike me. It's possible. I don't know why it is called bhringa. It is probably some sasya. Okay, name of an oshadi, a herb which is called bhringaraja. Okay. Adya atra samapayamaha. Dhanyavadah.